पिनाकपाणेः कोणत्रयस्थं कुलदैवतन्नः इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमो नमः। शुक्लां वरदनं विष्णुं सुवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेते सर्वविघ्नोपशान्तये। मुपस्य बालकस्य समस्तमङ्गलावाप्तिम् उद्दिश्य विशेषताः प्रतिमासे मासे मृगशिरो नक्षत्र जन्मनक्षत्र पुण्यकाले देवी माहात्म्य आराधन दुर्गा सप्तशती पारायण महामङ्गलवैभव प्रथममासाद्य करिष्ये। प्रार्थनां करिष्ये। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्ये सर्वदा। सर्वदेव प्रजश्रेष्ठ विघ्नेश गणनायक त्वामुपासृजत्कर्म तत्कर्म सफलं कुरु। गौरीं धर्माग्रमणां गां ज्ञानाग्रमणाः कुम्भां वैराग्याग्रमणां गां ऐश्वर्याग्रमणां गां पद्माग्रमः पद्मस्य देवतायै नमो नमः। पद्मकोशे कफे चूडामणिस्तदा ज्ञानां देहनाशाय भक्तानां अभयाय च धारयन्त्यानुधानीतं देवानां च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि। त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि। स्याम्बिकासुरः छिनत्तिदात् पुरुषात् तदगेवा सुकृतं देवी शिक्षेदसायिकाः दुर्गागी दुर्गवारागी सारागी सर्वकारिण्ये ख्याप्ते दैव घटनागी धूम्रागी नमः। अधिसौम्याद रुद्रागी नतास्तस्यै नमो नमः। सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। निशुम्भच्चैवान्यान् महासुरो नन्द गोवर्गे जाता यशोदा गर्भसम्भव ततस्तपरायन्ते सुरतसरितं चण्डिके रक्तदक्षिणे ब्राह्मणे तवो मां तोपक्ष्यन्ते स्वदस्वदस्सद्धिमन्ते वदामि अहमेव स्वयमिदं वदामि देवेभिरुतमानोषेभिः यं कामयेतन्तमुग्रं करणोमिदं ब्रह्माणं तमसुं तं सुमेधाम् अहं रुद्रायतनुरातनोम्य ब्रह्मद्विषे सर्वेऽहं तपावो अहं जनाय समदं तनोम्यहं या वा पृथिवी आविवेश अहं सुवेदरमस्य मुहूर्तं मयोनिरप्स्वाम् अन्तः समुद्रे ततो विदत्ते भुवनानि विश्वोताम् उद्यामुस्मनोपस्पृशामि। मे देवी प्रसादात् महेश्वरीम् अपराधसहस्राणि क्रियन्ते हर्षं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरि। आवाहनं न जानामि न जानामि विसर्जनं पूजाविधिं न जानामि क्षमस्व परमेश्वरीम्। कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे गृहाणाच्च मां प्रीत्या प्रसीद परमेश्वरि। अज्ञानात्मजे भ्रान्त्या न्यूनमधिकं कृतं तत्सर्वं संयतां देवी प्रसीद परमेश्वरी। अद्यकृत श्रीदेवी महात्म्यपारायण भगवती सर्वात्मिका चण्डिका परमेश्वरी प्रीयतां जगदम्ब। योपां वेदात्मान् भगवान् विष्मान् भवति चन्द्रमापापामुष्टं भवान् विजानुष्मान् एवं वेदा योपां।